श्रीमहागणाधिपतये नमः। ओं श्रीगुरुभ्यो नमः। ओं श्रीमहासरस्वत्यै नमः। श्रीपुरुषसूक्तम्। ओं तच्चं जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगादभेषजं शं नो अस्तु द्विपदे शं चतुष्पदे। ओं शान्ति शान्ति शान्तिः। ओं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो ऋत्वा अच्चदिष्टदशाङ्गुलं पुरुष एवेदघं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागंश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यां तं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात्मनः ततो विश्वन्व्यक्रामतो शासनानशने अपि तस्माद् विराडजायत विराजो अधिपुरुषः स जातो अच्छरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वदा वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मः शरद्दविः सप्तास्यासनि परदयः त्रिसप्तः समिदकृदाः देवा यद्यज्ञं तन्वानाः अभद्रं पुरुषं पशुं तं यज्ञं परिप्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये तस्माद्यज्ञः सर्वहुतः समृतं वृषदाज्यं पशुगस्तागश्चक्रे वायव्यान् आरण्यान् गृहाम्याश्च ये तस्माद्यज्ञः सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मादो यजुस्तस्मादजायत तस्मादश्व अजायन्त एकेचो भयादतः गावो हजज्ञिरे तस्माज्ञाता अजावयः यत्पुरुषं व्यदतुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु का ऊरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्त्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अविवदन्यदास्ते धाता पुरस्ताद्यमुदाजहार चक्रः प्रविद्वान् प्रतिशच्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजं तदेवाः स्थानि धर्माणि प्रथमान्यासन् तेनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्बोधः पृथिव्यैरसाच्च विश्वकर्मण समवर्तदादि तस्य त्वष्टाविदद्रूपमेदि तत्पुरुषस्य विश्वमायानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तं सह परस्तादो तमेवं विद्वानमृत इह भवति नान्यपन्था विद्यते अयनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपदे यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवानमग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणाम्। ओं तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये
दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगाद भेषजं शं नो अस्तु द्विपदे ॐ चतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् इति पुरुषसूक्तम्।